श्रीबटुकभैरवाष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। श्री उमामहेश्वराभ्यां नमः। श्रीगुरवे नमः। श्रीभैरवाय नमः। ॐ अस्य श्रीमदापदुद्धारक बटुकभैरवाष्टोत्तरशतनामस्तोत्रस्य बृहदारण्यकऋषिः अनुष्टुप्छन्दः। श्रीमदापदुद्धारक बटुकभैरवो देवता। बं बीजं ह्रीं बटुकाय इति शक्तिः। प्रणवः कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं वं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसासी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कंकालः कालशमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः। अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभानवान्। नागहारो नागपाशो व्योमकेशः कपालभ्रेन्। त्रिनेत्रतनयोडिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेषश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः सिद्धः शङ्करः प्रियबान्धवः। अष्टमूर्तिर्निधेशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कंकालधारी मुण्डी च नागयज्ञोपवीतिकः। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गा दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि। ह्रीं ॐ अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मयाति कथितं देवी रहस्यं सर्वकामदं। य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं। न तस्य दुरितं किञ्चिन्न रोगेभ्यो भयं भवेत्। न च मारी भयं किञ्चिन्न भूत भयं क्वचित्।
न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो महाघोरे तथा दुःस्वप्नदर्शने पातकेभ्यो भयं नैव यः पठेत् स्तोत्रमुत्तमम् मारीभये राजभये तथा चौराग्निजे भये औत्पत्तिके महाघोरे तथा दुःस्वप्नदर्शने बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम् सर्वं प्रशममायाति भयं भैरवकीर्तनात् 11,000 तो पुरश्चरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरमतन्द्रितः स सिद्धिं प्राप्नुयादिष्टां दुर्लभामपि मानवः षण्मासं भूमिकामस्तु जपित्वा प्राप्नुयान्महीम् राजशत्रुविनाशार्थं पठेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शात्रवान् जपेन्मासत्रयं मर्त्यो राजानं वशमानयेत् धनार्थी च सुतार्थी च दारार्थी चापि मानवः पठेन्मासत्रयं देवी वारमेकं तथा निशि धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगी भयात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवि सत्यं न संशयः निगडिश्चापि बद्धो यः कारागेहे निपातितः शृङ्खला बन्धनं प्राप्तं पठेच्चैव दिवानिशि यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् अप्रकाश्यं परं गुह्यं न देयं यस्य कस्यचित् सुकुलीनाय शान्ताय ऋजवेदम्भवर्जिते दद्यात् स्तोत्रमिमं पुण्यं सर्वकामफलप्रदं जजाप परमं प्राप्यं भैरवस्य महात्मनः भैरवस्य प्रसन्नाभूत् सर्वलोकमहेश्वरी भैरवस्तु प्रहृष्टो भूत् सर्वगः परमेश्वरः जजाप परया भक्त्या सदा सर्वेश्वरेश्वरीम् इति श्रीबटुकभैरवाष्टोत्तरशतनामस्तोत्रम् श्रीबटुकभैरवार्पणमस्तु।